विगाहे तीर्थबहुलां शीतलां गुरुसन्ततिं श्रीनिवासदयाम्भोदेः परिवाहपरम्परां ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। अथ निर्विकल्पकवादः। एतावत्पर्यन्तं प्रत्यक्षस्य लक्षणं, प्रत्यक्षे कारणभूतस्य सन्निकर्षस्य निरूपणं च कृतम्। इतः परं प्रत्यक्षं द्विविधं, निर्विकल्पकं सविकल्पकं चेति विभागपूर्वकं निर्विकल्पकसविकल्पकयोः लक्षणप्रामाण्यादिकं विचार्यते। तत्र आदिमं वाक्यं तच्च प्रत्यक्षं द्विविधं निर्विकल्पकं सविकल्पकं चेति एतावता निरूपितं यत् प्रत्यक्षं तत् द्विप्रकारकं भवति। सविकल्पकप्रत्यक्षं निर्विकल्पकप्रत्यक्षं चेति। तत्र निर्विकल्पकप्रत्यक्षं सविकल्पकप्रत्यक्षं चेति। तत्र प्रथमतः निर्विकल्पकप्रत्यक्षस्य लक्षणं वदति। तत्र नामजात्यादियोजनारहितं वैशिष्ट्यानवगाहि निष्प्रकारकं निर्विकल्पकं। तत्र नाम निर्विकल्पकसविकल्पकयोर्मध्ये निर्विकल्पकं नाम नामजात्यादियोजनारहितं। नाम संज्ञा, जातिः, अनन्तरं गुणः, क्रिया इति चतुष्टयं। संज्ञा जाति गुणक्रियारहितं वैशिष्ट्य अनवगाहि। संज्ञा जाति गुणक्रियादि वैशिष्ट्य अनवगाहि, वैशिष्ट्यं नावगाहते यत् अतएव निष्प्रकारकं प्रकारशून्यं यज्ञानं तत् निर्विकल्पकम् इत्युच्यते। अत्र नामजात्यादियोजनारहितम् इत्यस्यैव विवरणं वैशिष्ट्य अनवगाहि इति। वैशिष्ट्य अनवगाहि इत्यस्यैव निष्प्रकारकमिति विवरणं। तथा च यस्मिन् ज्ञाने प्रकारः न भवति तज्ज्ञानं निर्विकल्पकमित्युच्यते। इतः परम् एतादृशं निर्विकल्पकज्ञानम् अस्ति इत्यत्र प्रमाणं नास्ति इति आशङ्कां कृत्वा तत्र प्रमाणं वक्तुम् आरभते। ननु ज्ञानत्वं सविकल्पकभिन्नवृत्ति इत्यत्र किं मानं? प्रत्यक्षं सर्वमपि सविकल्पकमेव भवति, सप्रकारकमेव भवति। सप्रकारकप्रत्यक्ष अभिन्नं निष्प्रकारकज्ञानरूपं निर्विकल्पकं ज्ञानमस्ति इत्यत्र प्रमाणमेव नास्ति। ज्ञानञ्चेत् सविकल्पकमेव, ज्ञानत्वञ्च सविकल्पक एव वर्तते। सविकल्पकभिन्ने निर्विकल्पकज्ञाने ज्ञानत्वं नास्ति। अर्थात् निर्विकल्पकज्ञानं न प्रामाणिकम् इति प्रश्नः। तत्र वदति निर्विकल्पकज्ञाने प्रत्यक्षं प्रमाणं वा, अनुमानं प्रमाणं वा, शब्दः प्रमाणं वा। प्रत्यक्षं निर्विकल्पज्ञाने प्रमाणं न भवितुमर्हति। कुतः? निर्विकल्पकं ज्ञानम् अतीन्द्रियम्, इन्द्रियेण ग्रहीतुं न शक्यते। अतः अतीन्द्रियत्वात् निर्विकल्पकज्ञानस्य तत्र प्रत्यक्षं प्रमाणं न भवितुमर्हति। असिद्धेः अतीन्द्रियत्व अभ्युपगमाच्च निर्विकल्पकं ज्ञानमेव नास्ति। निर्विकल्पकज्ञानम् अस्ति इति स्वीकारेपि तज्ज्ञानम् अतीन्द्रियं भवति। अतः तत्र प्रत्यक्षं प्रमाणं न भवति। न च व्यवहारः, इदं निर्विकल्पकम् इत्याकारकः व्यवहारः अथवा प्रवृत्तिः, पुरुषाणां या प्रवृत्तिः सा प्रवृत्तिर्वा निर्विकल्पकमिति व्यवहारो वा निर्विकल्पप्रत्यक्षे प्रमाणम् इति नाशङ्कनीयम्। तस्य व्यवहारस्य प्रवृत्तेर्वा सविकल्पकसाध्यत्वात् सर्वोपि सप्रकारकज्ञानानन्तरमेव प्रवर्तते। इदं वस्तु एतन्नामकम्, एतद्गुणकम्, एतज्जातियुक्तम्, एतत्क्रियाकारी इत्याकारकज्ञानानन्तरमेव अत्र व्यवहारः प्रवर्तते। तस्मात् व्यवहारस्य सविकल्पकसाध्यत्वात् व्यवहारः सविकल्पके एव प्रमाणं, न तु निर्विकल्पके। मास्तु सर्वेषामपि एवम् अनुभवः वर्तते। इदं मया न विवेचितं पूर्वम्, अधुना विवेचयामि। एकं वस्तु गृहीत्वा वदति, इदं वस्तु पूर्वं मया न विवेचितं,
न विवेचितं नाम एतादृश एतन्नामकम् एतज्जातियुक्तम् एतद्गुणकम् इत्येवं रूपेण पूर्वं न विवेचितम् इदानीं तु इदं वस्तु एतन्नामकमिति विवेचयामि इति अनुभवः वर्तते। एकं वस्तु कश्चित् पश्यति दृष्ट्वा च एवं वदति इदं पूर्वं न मया विवेचितम् इदानीं विवेचितमिति। एतादृश अनुभवबलात् निर्विकल्पकज्ञानं सविकल्पकज्ञानं च सिद्ध्यति। इदं न विवेचितम् इत्यनेन निर्विकल्पकज्ञानम्, अधुना विवेचयामि इत्यनेन सविकल्पकज्ञानम्। एतादृश अनुभवद्वयं निर्विकल्पके सविकल्पके च प्रमाणम् इति नाशङ्कनीयं। तत्रापि सविकल्पकज्ञानमेव पूर्वं न विवेचितम् इदानीं न विवेचयामि इति अनुभवे विषयीक्रियते। इदं न विवेचितमित्यस्य एतस्मिन् वस्तुनि बहवो गुणाः सन्ति, बहूनि विशेषणानि सन्ति। बहुषु विशेषणेषु मध्ये पूर्वं कतिपयविशेषणविशिष्टतया एव मया ज्ञातम्, इदानीमेव सकलविशेषणविशिष्टतया मया ज्ञायते। अतः पूर्वं न विवेचितमित्यस्य अल्पविशेषणविशिष्टतया ज्ञातं, बहुविशेषणविशिष्टतया न ज्ञातम्। इदानीं विवेचयामि इत्यस्य बहुविशेषणविशिष्टतया जानामि इत्यर्थः। एवञ्च विशेषणविशिष्टविषयकं सविकल्पकज्ञानमेव उभयोः अनुभवयोः विषयः। न विवेचितम् इति अनुभवस्य विवेचितमिति अनुभवस्य च विषयः। एवञ्च बहुविशेषणज्ञानाज्ञानाभ्यां तदुपपत्तेः एतादृश अनुभवस्य उपपत्तेः अयञ्च अनुभवः सविकल्पके एव प्रमाणं न तु निर्विकल्पके। तर्हि इदानीं प्रत्यक्षं न प्रमाणं निर्विकल्पके, व्यवहारोऽपि न प्रमाणम्, अनुभवोऽपि न प्रमाणम् इति उक्तम्। इतः परं वदति अनुमानं प्रमाणं निर्विकल्पकज्ञाने। अनुमानप्रकारः गौरिति प्रत्यक्षं विशेषणज्ञानजन्यं विशिष्टज्ञानत्वात् अनुमितिवत् इति। अयं गौः इति प्रत्यक्षं सर्वेषां जायते। इदञ्च प्रत्यक्षं विशेषणज्ञानजन्यं। गौः इत्यस्य गोत्वविशिष्टः इत्यर्थः। अत्र गोत्वं विशेषणं, गोव्यक्तिः विशेष्यम्। अत्र गोत्वविशिष्ट गोविषयकं यत् प्रत्यक्षम् अयं गौः इत्याकारकं तत् गोत्वरूपविशेषणज्ञानजन्यं। गोत्वरूपविशेषणज्ञानादेव जायते। कुतः? विशिष्टज्ञानत्वात्। यद्यत् विशिष्टज्ञानं तत्सर्वं विशेषणज्ञानजन्यं भवति। यथा अनुमितिः, पर्वतो वह्निमान् इत्याकारक अनुमितिः धूमेन लिङ्गेन जायते। अत्र पर्वतो वह्निमान् इत्यनुमितिः वह्निविशिष्टपर्वतविषयिणी अनुमितिः। एवञ्च वह्निविशिष्टपर्वतविषयक अनुमितिं प्रति वह्निज्ञानं कारणं। यः पूर्वं वह्निं न जानाति तस्य वह्निमान् पर्वतः इति विशिष्टानुमितिर्न भवति। एवञ्च विशिष्टज्ञानस्य अनुमितेः यथा विशेषणजन्यत्वम् अस्ति तथा अयं गौः इति गोत्वविशिष्टगोविषयकप्रत्यक्षस्यापि विशिष्टज्ञानत्वात् विशेषणज्ञानजन्यत्वम् आवश्यकं। तदेव विशेषणज्ञानं निर्विकल्पकमित्युच्यते। विशेषणमात्रविषयकं यज्ञानं तत् निर्विकल्पकं, विशेषणविशिष्टव्यक्तिविषयकं यज्ञानं तत् सविकल्पकम्। एवञ्च इदम् अनुमानं निर्विकल्पकज्ञाने प्रमाणम् इति शङ्का। तदुपरि अवान्तरशङ्का भवति। इदमनुमानं निर्विकल्पकज्ञाने प्रमाणं न भवति इति अवान्तरशङ्का। कथमिति चेत् अथ विशेषणविशेष्यज्ञानसामग्रीतः साकाङ्क्ष उभयविषयम् एकं विशिष्टज्ञानम्। अत्र अयं गौः इति यत् विशिष्टज्ञानं जायते तत्र गोत्वं विशेषणं गोव्यक्तिः विशेष्या भवति। अत्र गोव्यक्तिः गोत्वमिति उभयम् अयं गौः इति ज्ञाने भासते। उभयोः सामग्री का, भानसामग्री का इत्युक्ते इन्द्रियसन्निकर्षे एव सामग्री। गोव्यक्त्या साकं चक्षुरिन्द्रियसंयोगः वर्तते, गोत्वेन साकं चक्षुरिन्द्रियसंयुक्तसमवायः सन्निकर्षः वर्तते। एवञ्च प्रत्यक्षसामग्री उभयोः अस्ति। विशेषणेपि चक्षुस्संयुक्तसमवायरूपसन्निकर्षः, विशेष्ये गोव्यक्तौ चक्षुस्संयोगरूपसन्निकर्षः।
एवञ्च विशेषणविशेष्य ज्ञानसामग्रीवशात् गोत्वरूपविशेषण गोरूपविशेष्य उभयविषयकम् एकं विशिष्टज्ञानं जायते। तत्र पूर्वं विशेषणज्ञानमिति मास्तु, युगपत् एककाले एव उभयत्रापि सन्निकर्षस्य वर्तमानत्वात् एकस्मिन्नेव काले गो उभयविषयकम् एकं ज्ञानं जायते। तत्र पूर्वं गोत्वज्ञानं तदनन्तरं गोत्वविशिष्टगोज्ञानमिति कुतः इति शङ्का। उभयविषयकम् एकं विशिष्टज्ञानं तत्र प्रत्यक्षे योग्य इन्द्रियसन्निकर्षात् योग्यं यत् गोत्वं योग्याया गोव्यक्तिः उभयोरपि इन्द्रियसन्निकर्षः वर्तते इति कृत्वा गो उभयविषयकं ज्ञानं युगपत् जायते। एवम् अनिमितौ पर्वतोऽन्यमानित्यनिमितौ पक्षधर्मतावशात् धूमस्य पर्वतवृत्तित्वबलात् जायमानाया अनिमितिः सा वह्नित्वेन प्रकारेण वह्निं पर्वतञ्च अवगाहते। तत्र व्यापकतावच्छेदकं वह्नित्वं, तद् धूमो व्याप्यः वह्निः व्यापकः, व्यापकतावच्छेदकं वह्नित्वम्। एवञ्च व्यापकतावच्छेदकवह्नित्वेन प्रकारेण वह्निं पर्वतञ्च उभयम् अवगाहमाना या पर्वतो वह्निमानित्यनुमितिः। एवं शाब्दबोधेपि योग्यतावशात् अयं घटः इति वाक्यश्रवणानन्तरम् अयं घटत्वविशिष्टः इति शाब्दबोधो जायते। तत्रापि घटे घटत्ववत्वरूपयोग्यतावशात् गोत्वरूपेण घटत्वरूपेण घटस्य भानं भवति शाब्दबोधे। एवञ्च सामग्रीवशात् जायमानं ज्ञानं सर्वमपि युगपति विशेषणविशेष्य उभयविषयकं भवति इति कृत्वा पूर्वं विशेषणज्ञानं तदनन्तरं विशिष्टज्ञानमिति क्रमः नास्ति। अतः निर्विकल्पकं विशेषणज्ञानरूपं निर्विकल्पकं न सिद्ध्यति इति शङ्का। तदनन्तरं वदति भवतु अयं गौः इत्यादि विशिष्टज्ञानं विशेषणज्ञानं विनापि भवतु नाम प्रतिविज्ञारूपम् एकं प्रत्यक्षं वर्तते, सोऽयं देवदत्तः इति प्रतिविज्ञारूपं ज्ञानं। तत्र पूर्वं देवदत्तः काश्यां दृष्टः, इदानीम् अस्मिन् नगरे दृश्यते। तदा किं भवति, देवदत्तेन साकं चक्षुरिन्द्रियसन्निकर्षः वर्तते, पूर्वानुभवजन्यः संस्कारः वर्तते। पूर्वं तद्देशकालवर्तितया अयमेव दृष्टः, तादृशदर्शनवशात् संस्कारः वर्तते। तादृशसंस्कार इन्द्रियसन्निकर्षाभ्यां सोऽयम् इति तत्ताविशिष्टतया इदं तु विशिष्टतया च देवदत्तस्य ज्ञानं जायते। अत्र प्रथमतः तत्ताज्ञानं देवदत्ते इन्द्रियसन्निकृष्टे सति पूर्वानुभवजन्यसंस्कारवशात् तत्तायाः स्मरणं जायते। तत्ता नाम तद्देशतत्कालवृत्तित्वं, तद्देशतत्कालवृत्तित्वरूपविशेषणस्य स्मरणं जायते, इन्द्रियसन्निकर्षस्य वर्तते। अतः स्मरणसहितात् इन्द्रियसन्निकर्षात् सोऽयम् इति तत्ताविशिष्टदेवदत्तविषयकज्ञानं जायते। एतत् ज्ञानात् पूर्वं तत्ता स्मरणमस्ति, तदेव विशेषणज्ञानमित्युच्यते। विशेषणभूततत्ता स्मरण अनन्तरमेव सोऽयं देवदत्तः इति प्रतिविज्ञारूपप्रत्यक्षस्य जायमानत्वात् विशिष्टबुद्धौ विशेषणज्ञानं कारणमिति अवश्यं स्वीकरणीयम् इति शङ्का। तत्र वदति तत्तानुभवेपि संस्कारस्य अनुद्बोधात् विलोपाद्वा प्रतिविज्ञान अनुदयेन उद्बुद्धः संस्कारे एव प्रत्यासतितया विषयज्ञानार्थम् इन्द्रियसहकारी। तत्रापि किं वदति, आदौ स्मरणं, तत्तायाः स्मरणं, तदनन्तरं सोऽयमिति विशिष्टप्रत्यक्षमिति नास्ति। एककाले एव तत्तारूपविशेषणं देवदत्तञ्च अवगवाहमानं सोऽयमिति विशिष्टज्ञानम् एककाले एव जायते। तत्र इदन्त्वेन देवदत्तभानं प्रति इन्द्रियसन्निकर्षः कारणं, तत्त्वेन रूपेण देवदत्तभानं प्रति
पूर्वानुभवजन्यसंस्कारः कारणम्। एवञ्च संस्कारः यदि नास्ति तदानीं स्वयम् इति ज्ञानं न भवति। संस्कारः नष्टश्चेदपि स्वयमिति प्रतिविज्ञा न जायते। अतः संस्कारस्य आवश्यकता वर्तते। एवञ्च आवश्यकसंस्कारसहितेन इन्द्रियचक्षुस्सन्निकर्षेण स्वयमिति विशिष्टमेकं ज्ञानं जायते। अतः तत्रापि विशेषणज्ञानस्य पूर्वम् आवश्यकता नास्ति। उद्बुद्धसंस्कारे एव प्रत्यासत्तितया विशेषणज्ञानार्थम् इन्द्रियसहकारी। यथा अत्र भवतु नाम सुरभिचन्दनम् इति ज्ञानं जायते। तत्र चन्दने इन्द्रियसन्निकृष्टे सति सौरभांशस्य स्मरणं भवति। तदनन्तरं पुनः सौरभयुक्तम् इदं चन्दनमिति विशिष्टज्ञानं जायते। तत्र विशिष्टप्रत्यक्षे सौरभरूपविशेषज्ञानस्य कारणत्वम् अस्ति किल इति शङ्का तत्र वर्तते। तत्रापि पूर्वानुभूतसुरभिगन्धविषयक संस्कारः वर्तते किल, तादृशसंस्कारो वा संस्कारजन्यं सुरभिगन्धस्मरणं वा इन्द्रियस्य सहकारिकारणं भवति। अतः स्मरणसहकृतेन इन्द्रियेण सुरभिचन्दनमिति विशिष्टप्रत्यक्षं जायते। एवं भ्रमस्थलेपि शुक्तौ रटितभ्रमः यत्र जायते तत्रापि शुक्तिदर्शनानन्तरम् इदं रूपेण शुक्तिग्रहणानन्तरं सादृश्यवशात् रजतस्य स्मरणं जायते। अतः रजतस्मरणसहकृतम् इदं रजतमिति ज्ञानं जायते। तत्र किं वदति, भ्रमात्मकज्ञानमिति विशिष्टज्ञानं किञ्चित् नास्ति। रजतस्मरणम् इदमिति पूर्ववर्तिवस्तु प्रत्यक्षम् एताभ्याम् उपाभ्यामेव व्यवहारस्य सिद्ध्या इदं रजतमिति विशिष्टमेकं ज्ञानमेव नास्ति इति तत्रापि विशेषणज्ञानस्य कारणता न भवति। एवञ्च विशिष्टबुद्धौ विशेषणज्ञानस्य कारणत्वाभावात् निर्विकल्पकं ज्ञानं न सिद्ध्यति इति शङ्का। विशेषणज्ञानजन्यम् इति अनुमाने प्रत्यक्षस्य विशेषणज्ञानजन्यत्वमेव नास्ति इति शङ्का एतावता कृता उच्यते। तत्र समाधानं वदति, विशिष्टज्ञानं प्रति विशेषणज्ञानस्य कारणत्वम् आवश्यकं। साध्यप्रसिद्धि पदार्थोपस्थिति वाच्यत्वज्ञान तत्तानुभवानाम् अनुमित्यादि हेतुत्वम्। अनुमितौ साध्यप्रसिद्धिः कारणं। साध्यप्रसिद्धिः नाम साध्यस्य पूर्वं ज्ञानं विना अनुमितिर्न जायते इति सर्वैः अङ्गीक्रियते। एवं शाब्दबोधे पदार्थोपस्थितिः कारणम्। एकपदार्थविशिष्ट अपरपदार्थविषयकज्ञानमेव शाब्दबोधः। तत्र विशेषणीभूतपदार्थोपस्थितिः शाब्दबोधे कारणम्। एवं वाच्यत्वज्ञानञ्च कारणम्। प्रतिविज्ञायां तत्तानुभवः, पूर्वं तत्तानुभवः नास्ति चेत् इदानीं स्वयमिति प्रतिविज्ञा न जायते। अतः तत्तानुभवानां विशेषणज्ञानरूपाणाम् अनुमित्यादिरूपविशिष्टज्ञानं प्रति हेतुत्वम् अस्ति इति कृत्वा विशिष्टप्रत्यक्षेपि विशेषणज्ञानस्य कारणत्वम् अवश्यं वक्तव्यम्। साध्यप्रसिद्ध्यादिकं विना अनुमित्यादेः अभावात्, अनुमित्यादेः असम्भवात्। पूर्वं साध्यं यः न जानाति तस्य वन्यमान् पर्वतः इत्यनुमितिरेव न जायते। साध्यादिकञ्च विशेषणं, पर्वतो वन्यमान् इति अनुमितौ साध्यं विशेषणं, पर्वतः विशेष्यः। अतः साध्यप्रसिद्धिः कारणमित्युक्ते विशेषणज्ञानं कारणमित्येव पर्यवस्यति। एवञ्च अनुमितिं प्रति साध्यप्रसिद्धिः कारणं, शाब्दबोधं प्रति पदार्थोपस्थितिः कारणं, प्रतिविज्ञां प्रति तत्तानुभवः कारणमिति अनेककार्यकारणभावकल्पनापेक्षया विशिष्टबुद्धौ विशेषज्ञानं कारणमिति एकः कार्यकारणभावः कल्प्यते चेत् सर्वाण्यपि इमानि विशिष्टज्ञानानि उपपन्नानि भवन्ति। यद्यपि अनुमित्यादि प्रत्येकं प्रति साध्यादिविशेषणज्ञानत्वेन न कारणता,
प्रत्येकज्ञानं प्रति कारणत्वं नास्ति, तथापि अन्वितिं प्रति साध्यप्रसिद्धिः कारणं, साधबोधं प्रति पदार्थोपस्थितिः कारणमित्येवं प्रत्येकं कार्यकारणभावो नास्ति। तथापि अन्वितिशाब्दबोधादिषु विशिष्टबुद्धित्वं वर्तते। अतः अनुगतविशिष्टबुद्धित्वावच्छिन्नं प्रति साध्यप्रसिद्ध्याद्यनुगतविशेषणज्ञानत्वेन साध्यप्रसिद्ध्यादीनां कारणत्वं स्वीक्रियते। तथा च अयङ्गौः इति विशिष्टप्रत्यक्षस्यापि विशेषणज्ञानं कारणमिति सिद्ध्यति। कुतः विशिष्टज्ञानसामान्ये विशेषणज्ञानस्य कारणत्वमिति सामान्यकार्यकारणभावे सिद्धे सति विशिष्टज्ञानसामान्यान्तर्गत अयङ्गौः इत्याकारकप्रत्यक्षं प्रत्यपि विशेषणज्ञानस्य कारणत्वं सिद्ध्यति। तदेव विशेषणज्ञानं निर्विकल्पकमित्युच्यते इति एतावता आगतं। तदुपरि अवान्तरशङ्का स्यादेतत् वन्यमानित्यादिज्ञानं प्रति वन्यज्ञानस्य न विशेषणज्ञानत्वेन कारणता। भवद्भिः किमुक्तं, सामान्यतः कार्यकारणभावः उक्तः। अत्र पर्वतो वन्यमान् इत्याकारक अनुमितिं प्रति वन्यज्ञानं कारणं, केन रूपेण कारणं, विशेषणज्ञानत्वेन कारणमित्युक्तम्। एवं यदि उच्यते तर्हि कस्यचित् द्रव्यत्वेन रूपेण वन्यज्ञानमस्ति, द्रव्यम् इति जानाति। द्रव्यमित्युक्ते वन्यरपि द्रव्यमेव किल। अतः द्रव्यत्वेन रूपेण वन्यविषयकं ज्ञानं द्रव्यमित्याकारकं ज्ञानं कस्यचित् वर्तते, तस्य पर्वतो वन्यमान् इत्यनुमितिर्भवति वा? वन्यत्वेन रूपेण वन्यज्ञानं यस्य वर्तते तस्यैव पर्वतो वन्यमान् इत्यनुमितिर्भवति। द्रव्यत्वेन रूपेण वन्यज्ञाने सति पर्वतो वन्यमान् इत्यनुमितिः न भवति। अतः किं कर्तव्यमिति चेत् विशेषणज्ञानत्वेन सामान्यरूपेण कारणता वक्तुं न शक्यते, किन्तु विशेषणतावच्छेदकप्रकारकज्ञानत्वेन कारणत्वं वक्तव्यम्। अत्र पर्वतो वन्यमान् इत्यत्र वन्यः विशेषणं, विशेषणतावच्छेदकं वन्यत्वं, वन्यत्वप्रकारकज्ञानमेव कारणं। द्रव्यत्वं तु न विशेषणतावच्छेदकम्। एवञ्च विशिष्टज्ञानं प्रति विशेषणतावच्छेदकप्रकारकज्ञानमेव कारणं, न तु विशेषणज्ञानं कारणम्। अतः एतादृशकार्यकारणभावाभावात् निर्विकल्पकं कथं सिद्ध्यति इति। तदुपरि वदति, भवतु वन्यः इत्याकारकं ज्ञानं विशेषणतावच्छेदके भूतवन्यत्वप्रकारकं भवति, सत्यं। परन्तु तद्विशेषणज्ञानं भवति वा न वा? वन्यः विशेषणं, वन्यरित्याकारकज्ञानं विशेषणज्ञानमपि भवति। अतः विशेषणज्ञानत्वमपि तत्र अस्ति इति कृत्वा विशेषणज्ञानत्वेन कुतः न कारणत्वम् इति चेत् अत्र आलोचनीयं। वन्यः इत्याकारकज्ञाने वन्यत्वप्रकारकज्ञानत्वमपि अस्ति, विशेषणज्ञानत्वमपि अस्ति। तत्र केन रूपेण पर्वतो वन्यमान् इत्यनुमितिं प्रति वन्यज्ञानस्य कारणत्वमिति विचारे विशेषणज्ञानत्वेन कारणत्वं वक्तुं न शक्यते। कुतः? तस्य अतिप्रसक्तत्वात् अन्यथासिद्धेश्च। विशेषणज्ञानत्वं तावत् अन्यत्रापि वर्तते। द्रव्यम् इत्याकारकज्ञानेपि विशेषणज्ञानत्वम् अस्त्येव। वन्यरूपद्रव्यं किल, वन्यरूपद्रव्यविषयकत्वात् विशेषणज्ञानत्वम् अस्ति। विशेषणज्ञानत्वस्य द्रव्यमित्याकारकज्ञाने विशिष्टनुमितौ अकारणीभूते ज्ञानेपि सत्त्वात् तत् न कारणतावच्छेदकं। किञ्च विशेषणज्ञानत्वं विनापि विशेषणतावच्छेदकप्रकारकज्ञानेनैव पर्वतो वन्यमान् इत्यनुमितेः सिद्ध्या, अन्यथा सिद्ध्या च विशेषणज्ञानत्वस्य न कारणतावच्छेदकत्वं। न च तादृशविशेषणज्ञानजन्यत्वं साध्यं। तर्हि भवतु विशिष्टगौरिति प्रत्यक्षं विशेषणज्ञानजन्यम् इत्याकारक अनुमाने विशेषणज्ञानजन्यमित्यस्य विशेषणतावच्छेदकप्रकारकज्ञानजन्यम् इत्येव अर्थः भवतु। भवता तु विशेषणतावच्छेदकप्रकारकज्ञानस्य कारणत्वम् अङ्गीकृतं किल इति चेत् तर्हि किं भवेत्? गौरिति प्रत्यक्षं विशेषणतावच्छेदकप्रकारकज्ञानजन्यम् इति साधनीयं।
तत्तु निर्विकल्पकसाधकं न भवति। कुतः विशेषणतावच्छेदकप्रकारकज्ञानजन्यत्वं न अङ्गीक्रियते, निष्प्रकारकज्ञानजन्यत्वमेव किल अङ्गीक्रियते विशिष्टप्रत्यक्षस्य। अतः निष्प्रकारकज्ञानजन्ये विशिष्टप्रत्यक्षे विशेषणतावच्छेदकप्रकारकज्ञानजन्यत्वरूपसाध्याभावात् बाधः भवति। अतः विशेषणतावच्छेदकप्रकारकविशेषणज्ञानजन्यत्वं साध्यम् इति वक्तुं न शक्यते। तथा च कथं वा निर्विकल्पकज्ञानं सिद्ध्यति इति पुनः शङ्का। तत्र वदति तन्न विशिष्टवैशिष्ट्यज्ञानं प्रति विशेषणतावच्छेदकप्रकारकज्ञानं कारणम् उभयसिद्धं। भवता यदुक्तं विशिष्टज्ञानं प्रति विशेषणतावच्छेदकप्रकारकज्ञानं कारणमिति कार्यकारणभावः एव नास्ति। विशिष्टवैशिष्ट्यावगाहि ज्ञानं प्रत्येव विशेषणतावच्छेदकप्रकारकज्ञानं कारणं। यथा दण्डीपुरुषः इति ज्ञानं, तत् दण्डविशिष्टपुरुषः इति दण्डत्वविशिष्टदण्डवैशिष्ट्यावगाहि ज्ञानं तत्। तादृशज्ञानं प्रति अयं दण्डः इत्याकारकदण्डत्वप्रकारकज्ञानं कारणं। पुरुषे दण्डः विशेषणं, विशेषणे विशेषणं दण्डत्वं, तदेव विशेषणतावच्छेदकम् इत्युच्यते। अतः विशेषणतावच्छेदकप्रकारकज्ञानं विशिष्टवैशिष्ट्यज्ञानं प्रत्येव कारणं, न तु विशिष्टज्ञानं प्रति। विशिष्टज्ञानं प्रति तु विशेषणज्ञानमेव कारणं। तथा च विशेषणज्ञानजन्यत्वं विशिष्टज्ञानस्य आवश्यकं चेत् विशेषणज्ञानमेव निर्विकल्पकमिति अस्माभिरुच्यते। तथा च निर्विकल्पकसिद्धिः। यद्विशेषयोः कार्यकारणभावः तत्सामान्ययोरिति इति अपि बाधकं विना कार्यकारणभावनियमात् अन्यथा सामान्यकार्योच्छेदः। तदुपरि इदानीम् अनुमितिं प्रति साध्यप्रसिद्धिः, शाब्दबोधं प्रति पदार्थोपस्थितिः इति विशिष्यैव कारणत्वं वर्तते। विशिष्टज्ञानसामान्यं प्रति विशेषणज्ञानं कारणमिति कार्यकारणभावः सामान्यकार्यकारणभावः नास्ति इति शङ्कायां यद्विशेषयोः कार्यकारणभावः स तत्सामान्ययोरपि इति कश्चन न्यायः। इदानीं घटविशेषं प्रति दण्डविशेषादिकं कारणमिति कार्यकारणभावे सति घटसामान्यं प्रति दण्डसामान्यं कारणमिति सामान्यकार्यकारणभावोऽपि सिद्ध्यति किल। तद्वत् ज्ञानविशेष अनुमितिं प्रति विशेषणज्ञानविशेषसाध्यप्रसिद्धेः ज्ञानविशेषशाब्दबोधं प्रति पदार्थोपस्थितेः विशेषणज्ञानस्य च कार्यकारणभावे सिद्धे सति विशिष्टज्ञानसामान्यं प्रति विशेषणज्ञानं कारणमिति सामान्यकार्यकारणभावोऽपि सिद्ध्यत्येव। लोके कार्यकारणभावः द्विविधः। घटत्वावच्छिन्नं प्रति दण्डत्वाद्यवच्छिन्नं कारणमिति सामान्यकार्यकारणभावः, घटविशेषं प्रति दण्डविशेषकारणमिति विशेषकार्यकारणभावः। अतः विशेषकार्यकारणभावोऽपि लोके दृश्यते, सामान्यकार्यकारणभावोऽपि लोके दृश्यते। भवता सामान्यकार्यकारणभावः इति नाङ्गीक्रियते तर्हि विशेषकार्यकारणभावेनैव व्यवहारसिद्धौ घटादौ दण्डादेरपि सामान्यतः कार्यकारणभावो न सिद्ध्येते। अतः सामान्यकार्यकारणभावोऽपि अङ्गीकरणीयः। न च अतिप्रसङ्गः विशेषसामग्रीविरहेण तत्तत् कार्यविशेष अनुदयात्। सामान्यकार्यकारणभावे स्वीकृते सति इदानीं द्रव्यम् इत्याकारकज्ञानादपि पर्वतो वन्यमानिति अनुमितिर्भवतु इति शङ्का कृता किल। अतः सामान्यकार्यकारणभाव अङ्गीकारे द्रव्यत्वेन रूपेण वन्यज्ञानादपि पर्वतो वन्यमानिति अनुमितिर्भवतु इति अतिप्रसङ्गः पूर्वम् आपादितः। सः अतिप्रसङ्गः इदानीं न भवति। विशेषसामग्रीविरहेण तत्तत् कार्यविशेष अनुदयात्। द्रव्यत्वेन रूपेण वह्निभानं प्रत्यपि अत्र वह्निः यदि भासते तर्हि वह्निभासकसामग्री आवश्यका भवति। वह्निभासकसामग्री नास्ति चेत् द्रव्यत्वेनापि रूपेण वह्नेर्भानं न जायते।
तदेव विशेषसामग्रीविरहेण तत्तत् कार्यविशेष अनुदयात्। तदुपरि शङ्का। इदानीं विशिष्टज्ञानं विषयज्ञानजन्यं विशिष्टज्ञानत्वात् इति अनुमानमुक्तं। तस्मिन् अनुमाने परोक्षत्वम् उपाधिः इति शङ्का। इदानीं भवता प्रदर्शितानि उदाहरणानि सर्वाण्यपि परोक्षाणि भवन्ति। अनुमितिः, सार्धबोधः इत्यादीनि विशिष्टज्ञानानि परोक्षरूपाणि भवन्ति। अनुमितिः, सार्धबोधः इत्यादीनि विशिष्टज्ञानानि परोक्षरूपाणि भवन्ति। अतः परोक्षज्ञानेषु यद्यपि विषयज्ञानजन्यत्वम् अस्ति, यत्र यत्र विषयज्ञानजन्यत्वम् अनुमितिसार्धबोधादौ तत्र परोक्षत्वम् अस्ति। प्रत्यक्षे गौरिति प्रत्यक्षे तु परोक्षत्वं नास्ति। अतः साध्यव्यापकत्वात् साधन अव्यापकत्वाच्च परोक्षत्वम् उपाधिर्भवति इति इदम् अनुमानं सोपाधिकत्वात् दुष्टम् इति शङ्का। तत्र समाधानं वदति। इदानीम् उपाधिलक्षणं किं? साध्यव्यापकत्वे सति साधन अव्यापकत्वम् उपाधेर्लक्षणम्। इदानीं परोक्षत्वे साध्यव्यापकत्वमेव नास्ति। प्रतिविज्ञाप्रत्यक्षे सोऽयमिति प्रतिविज्ञारूपे प्रत्यक्षे विषयज्ञानजन्यत्वरूपे साध्यमस्ति, परोक्षत्वं नास्ति। अतः साध्यव्यापकत्वाभावात् परोक्षत्वम् उपाधिर्न भवति। नापि विशिष्टविषयणकत्वं पक्षेतरत्वादिति। तदुपरि परोक्षत्वम् उपाधिर्मास्तु, विशिष्टविषयणकत्वम् उपाधिः। यथा विषयज्ञानजन्यत्वं यत्र वर्तते अनुमित्यादौ तत्र वन्यविषयणकत्वम् अस्ति। अतः विशिष्टविषयणकत्वं यत्र अस्ति तत्रैव विशिष्टज्ञानजन्यत्वं भवति। गौः इति प्रत्यक्षे तु विशिष्टविषयणकत्वं नास्ति। गौरिति प्रत्यक्षे गोत्वं विषयणं, गोत्वे तु अन्यत् विषयणतया न किञ्चित् भासते। अतः अविशिष्टगोत्रविषयणकत्वमेव वर्तते, विशिष्टविषयणकत्वं नास्ति। अनुमित्यादौ तु वन्यविशिष्टवन्यविषयणकत्वम् अस्ति। एवञ्च विषयज्ञानजन्यत्वं यत्र भवता प्रदर्शितम् अनुमित्यादौ तत्र विशिष्टणकत्वम् अस्ति। पक्षे तु विशिष्टविषयणकत्वं नास्ति इति साध्यव्यापकता विशिष्टविषयणकत्वं पक्षे नास्ति इति अयम् उपाधिः इति शङ्का। पक्षावृत्तिः साध्यव्यापकस्य उपाधिर्भवति। तत्र वदति पक्षेतरत्वात् अयमपि उपाधिर्न भवति। यदा पक्षेतरत्वम् उपाधिर्न भवति तद्वत् विशिष्टविशेषणकत्वं पक्षः प्रत्यक्षं, प्रत्यक्षेतरेषु ज्ञानेष्वेव विशिष्टविशेषणकत्वम् अस्ति। एवञ्च पक्षेतरेष्वेव विशिष्टविषयणकत्वस्य सत्त्वात् इदं विशिष्टविषयणकत्वं पक्षेतरत्वतुल्यं। तस्मात् पक्षेतरत्वं यथा उपाधिर्न भवति तथा विशिष्टविषयणकत्वमपि उपाधिर्न भवति। तथा च किमागतम् एतावता विशिष्टज्ञानं प्रति विषयज्ञानं कारणमिति कार्यकारणभावो अस्ति इति कृत्वा इदानीं गौरिति विशिष्टप्रत्यक्षं प्रत्यपि विषयज्ञानं कारणं तदेव निर्विकल्पकमिति निर्विकल्पकसिद्धिः इति एतावत्पर्यन्तम् आगतं। तदुपरि पुनः प्रश्नः। मैवं तवापि स्मृतिवत् पूर्वानुभवस्य संस्कारद्वारा जनकत्वात् सिद्धसाधनात् इदम् अनुमानं सिद्धसाधनेन दूषितं भवति। अनुमानात् पूर्वं यदि साध्यं सिद्धं भवति तर्हि सिद्धसाधनमिति दोषः। प्रकृते गौः इति विशिष्टप्रत्यक्षं प्रति पूर्वानुभवः संस्कारद्वारा कारणं भवति। मैवं तवापि स्मृतिवत् पूर्वानुभवस्य संस्कारद्वारा जनकत्वात् सिद्धसाधनात्। इदानीं सिद्धसाधनमिति दोषः अस्मिन् अनुमाने प्रतिविज्ञाप्रत्यक्षं प्रति तत्ताविषयकपूर्वानुभवः कारणं। यदि तद्देशतत्कालवृत्तित्वेन पूर्वम्
अनुभूतवान् तमेव पुनः स्वयमिति प्रतिविजानाति। तथा च यथा वा स्मृतौ पूर्वानुभवः कारणं तथा प्रतिविज्ञाप्रत्यक्षेपि तत्ताविषयकः अनुभवः कारणं। स च अनुभवः संस्कारद्वारा कारणं भवति। एवञ्च विशेषणज्ञानजन्यत्वं प्रतिविज्ञाप्रत्यक्षे सिद्धमिति कृत्वा तत्साधने प्रत्यक्षसामान्ये विशेषणज्ञानजन्यत्वसाधने प्रतिविज्ञाप्रत्यक्षरूपे पक्षे पूर्वानुभवरूपविशेषणज्ञानजन्यत्वस्य पूर्वमेव सिद्धत्वात् सिद्धसाधनं नाम दोषः। तत्र शङ्कते न च अव्यवहितविषयणज्ञानजन्यत्वं साध्यम्। अत्र सोऽयमिति प्रतिविज्ञा अव्यवहितपूर्वक्षणे पूर्वानुभवः नास्ति। पूर्वानुभवस्तु पूर्वं तु तद्देश तत्कालवर्तितया बहुकालात् पूर्वम् अनुभूतवान्। अतः प्रत्यक्ष अव्यवहितपूर्वक्षणे विद्यमानं यद्विषयणज्ञानं तज्जन्यत्वं साध्यते। तत्तु प्रतिविज्ञायां न सिद्धमिति सिद्धसाधनमिति दोषो न भवति इति शङ्का। तत्र समाधानं वर्तते अप्रयोजकत्वात्। अव्यवहितपूर्वविषयणज्ञानजन्यत्वमिति किमर्थं साध्यते भवता? विषयणज्ञानजन्यत्वमित्येव अस्तु। अव्यवहितविषयणज्ञानजन्यत्वं यदि साध्यते तेन साकं हेतोः व्याप्तिर्नास्ति। विषयणज्ञानजन्यत्वेनैव व्याप्तिर्वर्तते। अप्रयोजकत्वात् नाम व्याप्तिशून्यत्वात् इत्यर्थः। प्रतिविज्ञावत् स्मृत्यैव उपपत्तेर्वा भवति नाम अव्यवहितविषयणज्ञानजन्यत्वं साध्यतां साधनेपि प्रतिविज्ञायां पूर्वानुभवः यद्यपि अव्यवहितपूर्वं नास्ति, पूर्वानुभवजन्यसंस्कारवशात् तत्ताम् इदानीं स्मरति। तत्ता स्मरणानन्तरमेव स्वयम् इति प्रतिविज्ञा जायते। स्मरणरूपं यत् तत्ताविषयकं ज्ञानं तदपि विषयणज्ञानमेव। एवञ्च अव्यवहितपूर्ववृत्ति तत्ता स्मरणरूपविषयणज्ञानजन्यत्वस्य प्रतिविज्ञायां सिद्धत्वात् सिद्धसाधनं दोषः। अव्यवहितविषयणज्ञानजन्यमिति साधनेपि सिद्धसाधनं दुर्वारमेव भवति। किञ्च स्मृत्यैव उपपत्तेर्वा विषयणज्ञानं प्रत्यक्षरूपमेव भवेदिति नास्ति नियमः। निर्विकल्पप्रत्यक्षरूपमेव भवेदिति नास्ति नियमः। स्मृत्यापि प्रतिविज्ञायां स्मृत्या यथा वा विशिष्टज्ञानं जायते तद्वत् सविकल्पकगौरित्यादिप्रत्यक्षेपि स्मृतिरूपविषयणज्ञानजन्यत्वमपि भवितुमर्हति। प्रत्यक्षरूपविषयणज्ञानजन्यत्वम् इति निर्बन्धो नास्ति। तथा निर्बन्धे सत्येव निर्विकल्पप्रत्यक्षं सिद्ध्येते इति तात्पर्यं। स्मृत्यैव उपपत्तेर्वा नापि तथैव अव्यवहितविषयण अनुभवजन्यत्वं साध्यम् अप्रसिद्धे प्रतिविज्ञानादौ व्यभिचाराच्च। एवञ्च यथा वा अव्यवहितविषयणज्ञानजन्यत्वं साधयितुं न शक्यते तथा अव्यवहितविषयण अनुभवजन्यत्वमपि साधयितुं न शक्यते। कुतः? प्रतिविज्ञायाम् अव्यवहितपूर्वम् अनुभवस्य अभावात् विषयण अनुभवस्य अभावात् अव्यवहितविषयणानुभवजन्यत्वरूपसाध्यस्य प्रतिविज्ञाप्रत्यक्षे अभावात् बाधः भवति। एवम् असिद्धेः साध्यस्य पूर्वम् अप्रसिद्धेरित्यर्थः। किञ्च प्रतिविज्ञानादौ व्यभिचाराच्च। यदि प्रतिविज्ञा पक्षान्तर्गता न भवति, प्रतिविज्ञा अतिरिक्तमेव प्रत्यक्षं पक्षः इत्युच्यते, तर्हि अव्यवहितविशेषणानुभवजन्यत्वाभाववति प्रतिविज्ञानादौ विशिष्टज्ञानत्वरूपहेतुसत्वात् व्यभिचारः भवति। तस्मात् इदमनुमानं सर्वदा दुष्टमेव भवति। अथ तत्कालोत्पन्नरूपादिविशिष्टप्रत्यक्षे संस्काराभावेन स्मरणाभावात् पक्षधर्मतापदेन निर्विकल्पकसिद्धौ अन्यत्रापि सामग्रीतौल्यात् तत्सिद्धिरिति चेन्न। तत्र पृच्छति कस्यचित् पुरुषस्य शुक्लः घटः
इति शुक्लरूपविशिष्टघटविषयकं प्रत्यक्षं जायते। इदं तु विशिष्टप्रत्यक्षं तत्काले इदानीमेव इन्द्रियसन्निकर्षकाले शुक्लो घटः इति शुक्लरूपविशिष्टघटप्रत्यक्षं जायते। तत्र तु शुक्लरूपविषयकः अनुभवः पूर्वं नासीत्। इदानीमेव कश्चन शुक्लः घटः पुरतः वर्तते। इदानीमेव शुक्लरूपविशिष्टो घटः इति प्रत्यक्षं जायते। अत्र शुक्लरूपात्मकस्य विषयणस्य ज्ञानं पूर्वं नासीत्। एवञ्च तत्कालोत्पन्नशुक्लरूपविशिष्टघटविषयकप्रत्यक्षं प्रति अनुभवो वा स्मरणं वा कारणमिति वक्तुं न शक्यते। पूर्वं शुक्लरूप अनुभव अभावात्। एवञ्च स्मरणवशात् अत्र विशिष्टप्रत्यक्षं जायते इति वक्तुं न शक्यते। किन्तु शुक्लरूपस्य प्रथमतः ज्ञानं तदनन्तरं शुक्लरूपविशिष्टो घटः इति ज्ञानम् इत्येव वक्तव्यं। तथा च एतदनुसारेण निर्विकल्पप्रत्यक्षस्य सिद्धौ सत्याम् अन्यत्रापि यत्र पूर्वं विशेषणज्ञानमासीत् पश्चात् विशिष्टप्रत्यक्षं जायते तत्रापि निर्विकल्पकपूर्वकमेव सविकल्पकं जायते इति वक्तव्यम् इति शङ्का। तत्र समाधानं प्रत्युत्पन्नविशेषणस्थलैः शुक्लत्वादिविशिष्टशुक्लवैशिष्ट्यबोधः तत्र आलोचनीयं। तत्काले शुक्लो घटः इति यत् विशिष्टप्रत्यक्षं जायते तद् विशिष्टवैशिष्ट्यावगाहि प्रत्यक्षं। शुक्लत्वविशिष्टं यत् शुक्लं तद्विशिष्टो घटः इत्यर्थः। शुक्लो घटः नाम शुक्लविशिष्टो घटः इत्यर्थः। एवञ्च इदं विशिष्टवैशिष्ट्यावगाहि प्रत्यक्षम् इति अङ्गीक्रियते वा? अत्र पृच्छति। इदानीमेव यः शुक्लघटं पश्यति तस्य शुक्लो घटः इति यत् प्रत्यक्षं जायते तत् किं शुक्लवैशिष्ट्यावगाहि भवति अथवा अविशिष्टतद्विशिष्टबोधः? शुक्लत्वं शुक्लेन भासते, केवलं शुक्लविशिष्टो घटः इत्येव भासते। एवञ्च शुक्लत्व शुक्लविशिष्टघटविषयक प्रत्यक्षं वा इदं शुक्लत्वविशिष्टशुक्लविशिष्टघटप्रत्यक्षं वा इति विकल्पः। यदि तु शुक्लविशिष्टो घटः इति विशिष्टवैशिष्ट्यावगाहि इदं ज्ञानमित्युच्यते तर्हि विशिष्टवैशिष्ट्यावगाहि बुद्धौ विशेषणतावच्छेदकप्रकारकज्ञानस्य कारणत्वात् प्रथमतः शुक्लत्वस्मरणं तदनन्तरं शुक्लत्वविशिष्टशुक्लबोधः तदनन्तरं शुक्लत्वविशिष्टशुक्लविशिष्टो घटः इति ज्ञानम् इति क्रमः। यदि इदं ज्ञानं शुक्लत्वविशिष्टशुक्लविशिष्टघटावगाहि तत्र पूर्वं शुक्लत्वस्मरणं तदनन्तरं शुक्लत्वविशिष्टशुक्लः इति ज्ञानं तदनन्तरं शुक्लविशिष्टो घटः इति ज्ञानम् इति अङ्गीक्रियते। शुक्लत्वादिजातिस्मरणमेव वा सामान्यलक्षणया सकलरूपादिविषयमस्तु अथवा शुक्लत्वजातिं स्मरति तदनन्तरं शुक्लविशिष्टो घटः इति ज्ञानं जायते। यदि तु शुक्लत्वं शुक्लेन भासते किन्तु शुक्लविशिष्टो घटः इत्येव ज्ञानमित्युच्यते तर्हि अननुभवः लोकानुभवः तथा नास्ति। शुक्लत्वम् अगृहीत्वा शुक्लरूपस्य ग्रहणं न भवति। यदा घटत्वम् अगृहीत्वा घटस्य ज्ञानं न भवति तद्वत् शुक्लत्वम् अगृहीत्वा केवलं शुक्लविशिष्टघटः इति ज्ञानं लोकानुभवविरुद्धं भवति। एतावता किमुक्तं भवति? यदि विशिष्टवैशिष्ट्यबोधः इत्युच्यते तत्र आदौ शुक्लत्वस्मरणं ततः शुक्लत्वविशिष्टशुक्लविशिष्टबोधः इति अङ्गीक्रियते। एवञ्च निर्विकल्पकज्ञानं न साधयितुं शक्यते इति तात्पर्यं। पुनः शङ्कते अथ जागर आद्यविशिष्टानुभवः विशेषणज्ञानजन्यः
विशिष्टज्ञानत्वात् पुनरपि निर्विकल्पकसाधनार्थम् अनुमानं प्रयुङ्क्ते कश्चित् सुप्तो उत्थितः जागरणं जातं जागरण अनन्तरमेव अयं घटः इति कश्चित् अनुभवः जायते पश्यति घटं पश्यति अयं घटः इति अनुभवः जायते अयञ्च अयं घटः इत्यनुभवः घटत्वविशिष्टघटविषयकः अनुभवः अयं विशेषणज्ञानजन्यः घटत्वरूपविशेषणज्ञानजन्यः कुतः विशिष्टज्ञानत्वात् तदा च अनेन अनुमानेन निर्विकल्पं सिद्ध्यतु इति अत्र स्मरणं कारणमिति वक्तुं न शक्यते कुतः जागृद्दशायाम् इदं प्रथमतया इमं घटं पश्यति अयम् अतः इदं प्रथमतया यतः घटं पश्यति यतः पूर्वम् अनुभूतस्य घटस्य स्मरणमिति वक्तुं न शक्यते एवञ्च जाग्रत्कालीनः यः आद्यः विशिष्टानुभवः अयं घटः इति विशिष्टानुभवः सः विषयणज्ञानजन्यः इति साधने सति अत्र पूर्व अनुभवजनितस्मरणरूपविशेषणज्ञानात् अयम् अनुभवः जायते इति वक्तुं न शक्यते किन्तु अत्रैव प्रथमतः विशेषणप्रत्यक्षं निर्विकल्पकं तदनन्तरं विशिष्टप्रत्यक्षमिति स्वीकरणीयम् इति अनेन अनुमानेन निर्विकल्पकं सिद्ध्यते इति प्रतिज्ञा न च तत्र संस्कारद्वारा पूर्वविशेषण अनुभवः तज्जन्यविशेषणस्मरणं वा तत्र सम्भवति यतः आद्यः अयम् अनुभवः अस्ति इति कृत्वा पूर्वानुभवजनितसंस्कारद्वारा विशेषणस्मरणं वा न भवितुमर्हति विशेषण अनुभवोऽपि न भवितुमर्हति यथा प्रतिभिज्ञायां पूर्वानुभवजनितसंस्कारद्वारा अनुभवः तद्वत् अनुभवोऽपि अत्र न भवितुमर्हति उद्बोधकं विना संस्कारस्य स्मरणे विशिष्टबोधे वा सामर्थ्याभावादिति उद्बोधकं वक्तव्यम् एवञ्च इदानीम् आलोचनीयम् अत्र संस्कारद्वारा पूर्वविशेषणानुभवः तज्जन्यविशेषणस्मरणं वा तत्र न सम्भवति कुतः इत्युक्ते संस्कारं प्रति उद्बोधकं कारणम् उद्बोधकवशादेव इदानीं किं वक्तव्यम् आद्यः यः घटानुभवः एतादृशघटानुभवं प्रति अनुभवजन्यसंस्कारः कारणमिति वक्तव्यम् जन्मान्तरे घटं कश्चित् दृष्टवान् इदानीं घटं पश्यति एतादृशघटं प्रति घटे घटत्वं विशेषणतया भासते अतः घटत्वभानं प्रति जन्मान्तरीयः यः घटानुभवः तज्जन्यसंस्कारद्वारा अत्र पूर्वानुभवः कारणमिति वक्तव्यं संस्कारस्तु उद्बोधकं विना ज्ञानं जनयितुं न शक्नोति इति अत्र उद्बोधकं किञ्चित् वक्तव्यम् उद्बोधकञ्च अन्यत्र ज्ञानं दृष्टमिति तदेव वाच्यं ज्ञानवशादेव उद्बोधः भवति इति कृत्वा अत्र ज्ञानं वाच्यं न च तत् विशिष्टज्ञानमेव तत्रापि विशेषणज्ञानापेक्षायाम् अनवस्थापत्तेः इति आलोचनसिद्धिः अत्र को वा अभिप्रायः इति चेत् इदानीं कश्चित् घटं पश्यति चेत् अत्र घटत्वविशिष्टघटज्ञानं जायते किल अत्र घटत्वरूपविशेषणानुभवः एतादृशप्रत्यक्षं प्रति कारणमिति वक्तव्यं चेत् पूर्वानुभवः कारणमिति वक्तव्यं स च संस्कारद्वारा कारणमिति वक्तव्यं संस्कारस्य उद्बोधकं किञ्चित् अपेक्षितमस्ति अतः उद्बोधकं तु ज्ञानमेव भवति कदा सदृश अदृष्टचिन्ताद्याः स्मृतिबीजस्य बोधकाः इति आलङ्कारिकाः वदन्ति सदृशवस्तु दर्शनेन सदृशवस्त्वन्तरस्य ज्ञानं जायते एवञ्च घटस्य दर्शनेन एतत् सदृशस्य घटस्य ज्ञानम् आवश्यकं भवति अतः सदृशपूर्वं यः अनुभूतः घटः तत्सदृशः घटः इदानीं दृष्टश्चेत् एतद्दर्शनेन सदृशस्य घटान्तरस्य स्मरणं भवति इति किल लोकानुभवः वर्तते एवञ्च उद्बोधकं संस्कारस्य उद्बोधकमपि सदृशदर्शनादिकमेव उद्बोधकं भवति सदृशवस्तुज्ञानादिकमेव उद्बोधकं भवति
उद्बोधकं यत् सदृशवस्तुज्ञानं पूर्वानुभूतघटसदृशघटज्ञानं यद्वर्तते इदमपि यदि विशिष्टज्ञानं भवेत् उद्बोधकमपि यदि विशिष्टज्ञानं भवेत् तत्रापि विशेषणज्ञानापेक्षायां पुनः ज्ञानान्तरं तस्य उद्बोधकमिति वक्तव्यमिति अनवस्था भवति। तस्मात् इदानीन्तनमेव विशेषणज्ञानं विशिष्टप्रत्यक्षं प्रति कारणम्। एवञ्च प्रथमतः विशेषणं जानाति अनन्तरं विशिष्टं जानाति इत्येव क्रमः, न तु पूर्वानुभवस्य अत्र उपयोगः नास्ति इति निर्विकल्पकज्ञानसिद्धिः इति शङ्का। तदपि दूषयति। तन्न सत्यविज्ञाने संस्कार अनुद्बोधात्। इदानीं क्वचित् ज्ञानमस्ति अथापि संस्कारोद्बोधो न भवति। पूर्वदृष्टवस्तु सदृशं किञ्चित् वस्तु पश्यति अथापि पूर्ववस्तु स्मरति इति नास्ति निर्बन्धः। एवञ्च संस्कारोद्बोधः इति नियमो नास्ति। यस्मात् फलं भवति स ज्ञानविशेषस्तथेति चेत् यस्मात् ज्ञानात् स्मरणादिरूपकार्यं भवति सः ज्ञानविशेषः उद्बोधकः इति यद्युच्यते तर्हि अननुगतत्वात् सामान्यतः इदम् उद्बोधकमिति वक्तुं न शक्यते। विशिष्यैव उद्बोधकं तत्तज्ञानं वक्तव्यं भवति। यदनन्तरं दृश्यते फलं तदेव अननुगतमपि उद्बोधकं कल्प्यते फलबलादिति चेत् भवतः नाम अननुगतत्वेपि लोके यद्दर्शनानन्तरं यस्य स्मरणं भवति तद्दर्शनमेव तादृशस्मरणजनकसंस्कारस्य उद्बोधकमिति कल्पयामः इति यद्युच्यते तर्हि जागरकारणानन्तरं संस्कारोद्बोधो अस्ति इति तदेव कारणमस्तु। एवञ्च संस्कारस्य उद्बोधकं किञ्चित् वक्तव्यम्। इदानीं सुप्तोत्थितः जागृतः भवति। अत्र जागरणस्य यत् कारणम् अयं जागृति किल, जागरस्य यत् कारणं तदनन्तरमेव संस्कारोद्बोधः भवति इति भवता वक्तव्यं। तथा च जागरस्य यत् कारणं तदेव कारणं भवतु संस्कारोद्बोधः पुनः संस्कारद्वारा स्मरणञ्च कारणमिति किमर्थं कल्पनीयम्। एवञ्च विशेषणज्ञानं मास्तु इत्यर्थः। अत एव संस्कारोद्बोधे न नियतो हेतुरिति सदृशादृष्टचिन्ताद्याः स्मृतिबीजस्य बोधकाः इत्याहुः। एवञ्च स्मृतिबीजस्य संस्कारस्य बोधकाः अनेके भवन्ति, एकमेव इति निर्बन्धो नास्ति। तत्र स्थलानुसारेण अननुगता एव संस्कारस्य उद्बोधकाः भवन्ति इति कृत्वा जागरकारणादेव संस्कारस्य उद्बोधे स्मरणं जायते इति वक्तुं शक्यते। तादृशस्मरणबलादेव विशिष्टप्रत्यक्षं भवितुमर्हति, विशेषणस्मरणबलादेव। अत्र विशेषणज्ञानरूपं निर्विकल्पकं न सिद्ध्यति इति पुनः आक्षेपः। अपि च विशिष्टज्ञानत्वादित्यत्र व्यवच्छेद्यम् अविशिष्टज्ञानं तच्च अप्रसिद्धम्। एवञ्च प्रणिधानादिसूत्रमपि सङ्गच्छते मध्ये एकम्। अत्र संस्कारोद्बोधकारणानि नियतानि न भवन्ति, कारणानि अनेकानि भवन्ति इत्यत्र निरन्तराभ्यास इत्यादिसूत्रे संस्कारस्य उद्बोधकानि अनेकानि कारणानि उक्तानि, अतः नियतं कारणं संस्कारस्य उद्बोधकं न भवति इति अभिप्रायेण एवञ्च प्रणिधानादिसूत्रमपि सङ्गच्छते इत्युक्तम्। इतः परम् एतावता गौरिति विशिष्टप्रत्यक्षं विशेषणज्ञानजन्यं विशिष्टप्रत्यक्षत्वादित्यनुमाने विशेषणज्ञानजन्यत्वं न सिद्ध्यति इति साधितं। विशेषणज्ञानजन्यत्वं न सिद्ध्यति, निर्विकल्पकं न सिद्ध्यति इति साधितं। यद्यपि विशेषणज्ञानजन्यत्वे स्वीकृतेपि तज्ज्ञानं स्मरणरूपमेव भवितुमर्हति, निर्विकल्पकप्रत्यक्षरूपं भवितुं नार्हति इति अभिप्रायेण एतावता ग्रन्थेन उक्तम्। इतः परं हेतुदूषणं करोति। गौरिति विशिष्टप्रत्यक्षं विशेषणज्ञानजन्यं विशिष्टज्ञानत्वात् इति हेतुः। अत्र विशिष्टज्ञानत्वादिति किमर्थम् उक्तं? ज्ञानत्वादित्येव उच्यते। गौरिति विशिष्टज्ञानं विशेषणज्ञानजन्यं
ज्ञानत्वात् दण्डीपुरुषः इतिवत् इति ज्ञानवत् इत्येव वक्तुं शक्यते किल। तत्र विशिष्टज्ञानत्वात् इति हेतौ विशिष्टा इति यद्विषयणमुक्तम् अथवा अनुमितिवत् विशिष्टा इति यद्विषयणं तद्व्यर्थम् तदेव। अपि च विशिष्टज्ञानत्वात् इत्यत्र व्यवच्छेद्यं नाम विशिष्टा इति पदस्य व्यावर्तनीयं किमपि नास्ति इति विशिष्टपदं व्यर्थं। तदुपरिवर्त्य न अविशिष्टज्ञानव्यावर्तनार्थं विशिष्टज्ञानत्वात् इत्युक्तम्। अविशिष्टज्ञाने व्यभिचारवारणार्थं विशिष्टज्ञानत्वात् इत्युक्तम् इति चेत् अविशिष्टज्ञानमेव अप्रसिद्धम्। इदानीम् अविशिष्टज्ञानसाधनार्थमेव किल अयं प्रयासः क्रियते। अविशिष्टज्ञानमेव निर्विकल्पकम् इत्युच्यते। निर्विकल्पकसाधनार्थं यदा अनुमानं प्रयुज्यते तत्र अविशिष्टज्ञानव्यावृत्त्यर्थं विशिष्टे इति पदमिति कथं वक्तुं शक्यते। अविशिष्टज्ञानस्यैव अप्रसिद्धत्वात्। यदि अविशिष्टं ज्ञानं प्रसिद्ध्यति प्रत्यक्षादिना वा केनापि प्रकारान्तरेण सिद्धं भवति तर्हि इदम् अनुमानं किमर्थम्। अविशिष्टज्ञानसाधनार्थमेव किल अनुमानात् पूर्वमेव अविशिष्टज्ञानं प्रसिद्धं चेत् इदम् अनुमानं व्यर्थं भवति। अविशिष्टज्ञानं यदि अप्रसिद्धं तर्हि तद्व्यावर्तनार्थं विशिष्टा इति यद्विशेषणं दीयते तद्व्यर्थम्। अतः सर्वदा अयं हेतुर्दुष्टः। तदेव सिद्धो वा व्यर्थमनुमानं ज्ञानत्वञ्च स्वतः असिद्धव्याप्तिकं निर्विकल्पके व्यभिचारात् अनवस्थापातात् च तर्हि भवति नाम विशिष्टा इति पदं त्यज्यताम्। ज्ञानत्वात् इत्येव हेतुः। गौरिति विशिष्टप्रत्यक्षं विषयणज्ञानजन्यं ज्ञानत्वात् इत्येव अस्तु अनुमितिवत् इति चेत् तर्हि ज्ञानत्वमात्रं यदि हेतुः स्यात् तत्र ज्ञानत्वे साध्यव्याप्तिर्नास्ति। असिद्धव्याप्तिकं साध्यं विषयणज्ञानजन्यत्वं विषयणज्ञानजन्यत्वेन साकं ज्ञानत्वे व्याप्तिर्नास्ति। यत्र यत्र ज्ञानत्वं तत्र तत्र विषयणज्ञानजन्यत्वम् इति व्याप्तिर्नास्ति। कुतो नास्ति इत्युक्ते निर्विकल्पके व्यभिचारात्। भवता निर्विकल्पकमिति यत् प्रत्यक्षम् उच्यते तत्र ज्ञानत्वमस्ति। तत्र विषयणज्ञानजन्यत्वं नास्ति। विषयणज्ञानजन्यत्वाभाववति निर्विकल्पकज्ञाने ज्ञानत्वरूपे हेतुसत्वात् व्यभिचारः। अतः ज्ञानत्वमात्रं हेतुः इति वक्तुं न शक्यते। विशिष्टज्ञानत्वमित्युक्ते व्यवच्छेद्याप्रसिद्धिः इति पूर्वोक्तदोषः। ज्ञानत्वञ्च स्वतः असिद्धव्याप्तिकं निर्विकल्पके व्यभिचारात् अनवस्थापातात् च भवतु निर्विकल्पकमपि विषयणज्ञानजन्यम् इति चेत् तर्हि तदपि विषयणज्ञानं विषयणज्ञानजन्यमित्येवम् अनवस्था भवेत्। किञ्च विशिष्टज्ञानत्वं न तावत् वस्तुगत्या विशेषणविशेष्यज्ञानत्वं भवति। किं नाम विशिष्टज्ञानत्वं। हेतुतया उक्तं विशिष्टज्ञानत्वं कीदृशं विशेषणविशेष्य विषयकज्ञानत्वं। यज्ञानं विशेषणं विशेष्यञ्च विषयीकरोति तद् विशिष्टज्ञानं। यथा अयं गौः इति ज्ञानं गोत्वं गोव्यक्तिञ्च विषयीकरोति। अतः विशेषणविशेष्य उभयविषयकज्ञानत्वमेव विशिष्टज्ञानत्वम् इति यद्युच्यते तर्हि आलोचने व्यभिचारात्। आलोचनं नाम निर्विकल्पकज्ञानस्य आलोचनम् इति पारिभाषिकं पदम्। एतेषां मते नैयायिकानां मते निर्विकल्पकज्ञानेपि गोत्वमपि विषयः गौरपि विषयः, सविकल्पकज्ञानेपि गोत्वमपि विषयः गौरपि विषयः। परन्तु अनयोः किं वैलक्षण्यमित्युक्ते सविकल्पकज्ञाने विशेष्यविशेषणयोः सम्बन्धः भासते। गोः गोत्वस्य च सम्बन्धः समवायः भासते। निर्विकल्पकज्ञाने तु सम्बन्धो न भासते, परन्तु गोत्वं भासते गौरवपि भासते। इदानीं विशिष्टज्ञानत्वमित्यस्य विशेषणविशेष्य उभयविषयकज्ञानत्वमिति यद्यर्थः तर्हि निर्विकल्पकेपि विशेषणविशेष्य उभयविषयकत्वमस्ति।
तत्र विशेषणज्ञानजन्यत्वरूपं साध्यं नास्ति, अतः साध्याभावो भवति, तत्र विशिष्टज्ञानत्वसत्त्वात् व्यभिचारो भवति। नापि विशेषणत्वविषयकत्वं, विशेषणत्वविषयकं ज्ञानं विशिष्टज्ञानं। यथा अयङ्गौः इति सविकल्पके गोत्वं भासते, गौः भासते, गोत्वे विशेषणत्वमपि भासते। अयं विशेषः सविकल्पके गोत्वं भासते, गौरपि भासते, गोत्वस्य विशेषणत्वमपि भासते। निर्विकल्पके गोत्वं गौर्भासते, गोत्वस्य विशेषणत्वं न भासते। अतः विशेषणत्वविषयकज्ञानत्वं विशिष्टज्ञानत्वं तत्तु निर्विकल्पके नास्ति, न व्यभिचारः इति चेत् तत्र वदति किं नाम विशेषणत्वं, विशेषणत्वं नाम किम्? अतद्व्यावृत्तिबोधकज्ञानविषयत्वम्। इदानीं नीलो घटः इत्यत्र घटस्य नीलरूपं विशेषणम् इत्युच्यते। नीलरूपं किं करोति? घटापेक्षया, नीलघटापेक्षया यः अन्यः शुक्लघटादिः ततो व्यावृत्तिं जनयति, व्यावृत्तिबुद्धिं जनयति। अयं घटः शुक्लघटात् व्यावृत्तः नीलत्वात्। एवञ्च इतरव्यावृत्तिबुद्धिजनकज्ञानविषयत्वमेव विशेषणत्वम्। इदानीं विशिष्टज्ञानत्वं नाम किमिति चेत् विशेषणत्वविषयकज्ञानत्वम् इत्युक्ते अतद्व्यावृत्तिबोधजनकज्ञानविषयत्वविषयकत्वम् इति वक्तव्यम्। एतत् सर्वम् अयङ्गौः इति ज्ञाने भासते वा? अयङ्गौः इति ज्ञाने गवापेक्षया यः अतिरिक्तः तद्व्यावृत्तिविषयकबोधजनकज्ञानविषयत्वं गोत्वे अस्ति इति, गोत्वे एतादृशधर्मः नैव भासते। अतः विशेषणत्वविषयकत्वं बाधितं, विशिष्टज्ञाने बाधितम्।